विष्णवेदनस्तन्वन्ति पुंसम् शुक्राम् वयन्ति सूराय निर्निजम् विपामग्रे महीयुवाः अधक्षपापरिष्कृतो वाजाङ्गभिप्रगारते यदि विवस्वतो धियो हरिम् हिन्वन्ति जातवे तमस्य मर्दयामसि मधोरिन्द्रपातमः गङ्गाव आसभिर्दतुः पुरा नूनम् च सूरयाः गङ्गाधया पुराण्यानानमभ्यनूषत उदोग्रे बन्दधीतयोः देवानाम् नाम बिभ्रतीः समुक्षमानमव्यजेवाने पुनन्ति धर्मसिम् दूतम् न पूर्वचित्तया सासते मनीषिणाः सपूरानो मदिन्दमः सोमश्चमोषो सीदति वसौ नरेत आदधपतिर्वचस्यते धियः समृजते सुकर्माभिर्देवो देवेभ्यः सुतः विदेयदासु सन्धधर्मगीरपो विगाहते सुत इन्दो पवित्रार्यतो विनीयते इन्द्राणमत्सरिन्दमश्चमोष्वालिषीदसि अभीनाबन्दे अद्रुहप्रियमिन्द्रस्य काम्यम् वत्सन्नपूर्वायो निजातम् देहन्ति मातराः पुनानयन्दमाभरसो मद्विबर्हसं व्रजम् निपुष्यशिष्टानियाशुषो गृहे स्वन्धियम् मनोयुगम् सृजा वृष्टिम् न तञ्जतुः संवसो निवार्थीवा दिव्या च सोम पुष्यसि परीते जिग्युषो यथा धारा सुतस्य धावति गङ्गमानाव्याव्ययम् वारम् वाजीव सानसिः रत्ने दक्षायन कवे पवस्व सोमधारजा इन्द्राय पातवे सुतमित्राय वरुणाय च अपस्तवाजसादामः पवित्रे धारया सुतः इन्द्राय सोमविष्णवे देवेभ्यो मधुमुत्तमः त्वाम् विहन्ति मातरो हरिम् पवित्रे अद्रुहाः वत्सम् जातम् न धेनवः पवमानविधर्मणि पवमानमहि श्रवश्चित्रेभिर्यासि रश्मिभिः सर्धन्दमांसि जिघ्नसे विश्वानि दासुषो गृहे तरुण्याम् च मयम् व्रतपृथिवीम् चातीजभृषे प्रतिद्रापि वा मुञ्जसाः पवमानमहि त्वना भोरैनो अपि वादयमनाः हरिः ओ पुरोजीदेवो अन्धसुदायमादयित्मवे अपरस्वानम् स्नतिष्ठनसखायो दीर्घयुक्मम् यो धारयापापकया परिप्रस्यन्दते सुतः इन्दुरस्सो न कृत्याः तम् दुरोजमभीनरः सोमम् विश्वाच्या धिया यज्ञम् निन्वन्त्यद्रिभिः सुता सोमधूमत्तमाः सोमा इन्द्राय मन्दिनाः अपित्रावन्तो अक्षरम् देवान् गच्छन्तु गोमदाः इन्दुरिन्द्राय पवत इति देवासो अब्रुवन् वाचस्पतिर्मकस्य देविश्वस्येषा नवोजसा सहस्रधारः पवते समुद्रो वाचमीङ्खयः सोमःपदीरयीणाम् सखेन्द्रस्य दिवे दिवे अयम् भूषारजिर्भगः सोमः पुनानो अर्षति पदिर्विश्वस्य भूमानो व्यक्षद्रोदसी उभे समप्रियानोषडगा भोमदाय कृष्वजः सोमासः कृण्वते वसः पवमानास इन्दवः यभोजेष्ठस्तमाभरपवमानश्रवार्यम् यः पञ्चदर्शनीरभिरञ्जेन वनामहै सोमाः पवन्त इन्दभोस्मभ्यम् गातुभित्तमाः मित्रासु बाला रेपसः स्वाध्यः स्वर्विदाः
सुष्वानासोऽव्यद्रेभिश्चिदानागोरधिपचि युषमस्मभ्यमभिधस्समश्वरम् वसुविदाः एते भूतापि पश्चिदः सोमाः सो दध्याः शिरः सूर्यासो न दर्शदासो जिघत्नवोऽभ्युपाघृते प्रसन्नालस्यान्धसोमर्थो न वृतदद्वचाः अपस्वानमराधसंहरामकन्न भृगवः आजाविरत्ये अव्यतभुजेन पुत्रभोन्योः सरजारो न योषाणाम् वरो न योनिमासदम् वीरो दक्षसाधनो वियस्तस्तम्भरोदसी हरिष्पवित्रे अव्यतभेधान योनिमासदम् अव्योपारे विप्पवते सोमोगव्ये अधित्वचि कणिक्रतद्वृषा हरिरिन्द्रस्याभ्येति निष्कृतम् प्राणासि सुर्महीनाम् हिन्वन्मृतस्य दीहीतिम् विश्वावरिप्रिया भूवदद्विता उपकृतस्य भाष्यो ओरभक्तयद्गुहापदम् यज्ञस्य सप्तधामभिरधप्रियम् तेन कृतस्य धाराजा वृष्टेष्वेराजारयम् विमीते अस्य योजनापि सुक्रतोः यज्ञानम् सप्तमातरो वेधाम सा सतश्रिये अजम् ध्रुवोरजीनाम् चिकेतयत् अस्य व्रते सजोषसो विश्वे देवासो अद्रुहाः स्वार्गभवन्तिरन्तयो जुषन्तयत् गद्भमृतावृधो दृशे चारुमजीजनन् कविम् वङ्गष्टमध्वरे पूर्वस्पृहम् समीचीने अभिरित्मना यज्ञस्य मातरा अन्वानायज्ञमानुषज्ञदञ्जते कृत्वा शुक्रेभिरक्षभिर्णोरपव्रजम् दिवः इन्द्रनिधरस्यीतिम्राध्वरे प्रभो नानाय वेधसे सोमायव च उद्यतम् सृजन्नभरामतिभिर्जुजोषते परिवाराण्यव्यजागोभिरञ्जानो अर्षति त्रिशतस्था पुनानः कृणुते हरिः परिकोशम् मधुश्चुतमव्ययेवारे अर्षति अभिमानीर्षीणाम् सप्तनोषत अरिनेतामतीनाम् विश्वदेवो अदाभ्यः सोमः पुनानश्चम्बोर्विषद्धरिः परिदैवीरनस्वधा इन्द्रेण जाहि सरसम् पुनानो भागद्भागद्भिरवर्त्यः परिसप्त्यर्नवाजयुर्देवो देवेभ्यः स्तुतः जानसि पवमानो विधावति सखाय आनिषीरत पुनानाय प्रकाशत शिशुन्नयज्ञैर्परिभूषत श्रिये समी वत्सन्न मातृभिः सृजता गजसाधनम् देवाव्या अम्मदमभिद्विषवसम् पुनाता दक्षसाधनम् यथा सर्धाय वीतये यथा मित्राय वरुणाय सन्तमः अस्मभ्यम् तावसुभिरमभिवानीरनुषत गोभिष्टे वर्णमभिवासयामसि सनो मदानाम् पत इन्दो देवत्सरासि सखेव सख्ये गादुवित्तमो भव सनेमि कृध्यास्मदारक्षसङ्गम् चिदत्रिणम् अपादेवम् द्वयुमम् भो युयोधिनः संवत्सखायो मदाय पुराणमधिगायत श्रीदन्नयज्ञेश्वादयन्तकूर्तिभिः संवत्सजीव मातृभिरिन्दर्हिन्वानो अर्जते देवावीर्मदो मतिभिः परिष्कृतः अयम् रक्षाय साधनोऽयम् श्रद्धाय वीतये अयम् देवेभ्यो मधुमत्तमः सुतः गोमन्न इन्दो अश्वसुतः सुदक्षधन्व सुचिन्ते वर्णमधिकोषो दीधरम् स
नमो हरीनाम पदयिन्दो देवप्सरस्तमः सखे वसखे नर्यो रुचे भवा सने विद्मवस्मदा अदेवं कञ्चिदत्रिणम् साह्वाङ्गिन्दो परिबाधो अपद्वयम् इन्द्रमच्छ सुता जिमे वृषणम् जन्तु हरयः सृष्टि जाता स इन्द्रवः स्वर्विदाः अयम् भराजसा नसिरिन्द्राय भवते सुतः सोमो जेत्रस्य चेतति यथा विदे अस्येदिन्द्रो मदेष्वाद्राभम् गृह्णीतसा नसिम् वज्रम् च वृषणम् भरत्समप्सुजित् रथन् वासो भजाग्रेभिरिन्द्रायेन्दो परिस्रव युवन्तम् सुष्ममाभरास्वर्विदम् इन्द्राय वृषणम् मदम् पवस्व विश्वदर्शतः सहस्रयामापधिकृद्वीचक्षणः अस्मभ्यम् गातु वित्तमो देवेभ्यो मधुमत्तमः सहस्रम् जाहि पतिभिः कनिक्रदते अमस्वदेववीतजयिन्दो धाराभिरोजसा आकलसम्मधुमान् सोमरसदः सर्वद्रत्सावूदप्रदयिन्द्रम् मदाय वावृधुः त्वाम् देवासो अमृताय कम्पापुः आनस्तुदास इन्दवः पुनानाथावतारयिम् वृष्टिद्यावोरीत्यापः स्वर्विदाः सोमः पुनानभूर्मिणा व्योपारम् विधावति अग्रे वाचः पवमानः कलिक्रदते देभिर्हिन्वन्ति वाजिनम् वने क्रीळन्दमत्यविम् अभित्रे पृष्ठम् हदयः समस्वरन् असर्जिकलशाम् अभिमेढे सप्तिर्नवाजयुः पुनानो वाचम् जनयन्नदिष्वदत् अपदेहर्यतो हरिरदिह्वराम् शिरम् ह्या अभ्यर्षन् स्तोतृभ्यो वीरभद्यसाः अजापावस्वदे भजर्मधोद्धारा असृक्षत रेभन् पवित्रम् पर्येणि विश्वताः पदीतोषिम् गता सुतम् सोमोजगोत्तमम् हविः धन्वाञ्जो अप्स्वा अन्तरा सुषाभसो ममद्रीभिः नूनम् पूनानो वीभिः परिस्रवादब्धस्वरविन्दरः सुतेजिट्वाप्सुमदामो अन्धसा श्रीणन्तो गोभिरुत्तरम् परीसुमानश्चक्षसे देवमादनः क्रतुरिन्दुर्विचक्षणः ोपसानो अर्षसि आरत्नदा योनिमृतस्यासीदस्युत्सो देवहिरण्यजाः दुहानमोधर्दिव्यम् मधुप्रजम् रत्नम् सधस्तमासदत् आपृच्छम् धरुणम् वाज्यर्षतिभिर्दूतो वीचक्षणः पुनानः स्वभजाग्रे विरव्यो बाले परिप्रियः अभवोऽङ्गीरस्तमो मध्वा यज्ञम् मे विक्षणः सोमो मे द्वाङ्गावते गाधुमित्तमर्षिर्विप्राभिचक्षणः त्वम् कविरभवो देवमीतमासूर्यम् रोहयो दिवि सोमापुषुपानः स्वोत्रभिरधिष्टभिरवीणाम् अश्व एव हरिता जातिधाराया मन्द्रया जातिधाराया अनुपे गोमान् गोभिरक्षाः सोमो दुग्धाभिरक्षाः समुद्रन्न संवरणान्यग्मन्मन्दीमदायतोसते आसोमसुपानो अद्रेभिस्तिरो वाराण्यव्यया जनो न पुरिशम्भोर्विसद्धरिसरोवनेषु दधिषे समावृते तिरो अन्वानिषो नीले सत्यर्नवाजयोः अनुवाद्यः पवमानोपदेशिभिः सोमो विप्रेभिर्ऋक्पभिः रसो मदेन वीरये सिन्धुर्न विद्ये अन्नसा
प्रजाशामधिरो न जाग्रे विरच्छा कोशम् मधुस्तुतम् आगर्यतो अर्जुने अर्थे अव्यधप्रियः सूनुर्नवद्याः तमीं पञ्चवसोदसारथम् नदीष्वागपस्त्योः अभिसोमास आजवः पवन्ते मध्यम् मदम् समुद्रस्याधिविष्टभीमनीषिणो मत्सरासः सर्विदाः तरत्समुद्रम् प्रभवानभूर्विना राजा देवहृतम् बृहत् अर्षम् मित्रस्य वरुणस्य धर्मणा प्रहृन्वानहृतम् बृहत् गभिर्ये मानोहर्यतो वीचक्षणो राजा देवः समुद्रिजाः इन्द्राय मम देवतः स्वामो मरुत्वा ते सुतः सहस्रधारो अत्यव्यमर्षति तमी भजन्त्यायवाः पुनानश्चमोदनयन्मतिम् कविः स्वामो देवेषुरण्यति अपोवसानः परिगोभिरुत्तरस्येदन्वनेष्वव्यत सभाहम् सोमरारणसख्ययिन्दो दिवे दिवे पुरोणि बभ्रो निचरन्ति मामव परिधीरतिः उदाहन्नत्तमुतसोमते दिवा सख्याय बभ्रबूधानि दृढातपम् प्रमलिसूयम् परस्य गुणाजीवपप्तिम सृज्यमानः सुखस्तसमुद्रे वाचमिन्वसि स्वयम् पिशङ्कम् बहुलम् पूरस्पृहम् पवमानाभ्यर्षसि दानो वारे पवमानो अव्यये वृषावसक्रदो वने देवानाम् सोममवमाननिष्कृतम् गोभिरञ्जानो अर्षसि अपस्वभाजसातजेभिविश्वानिकाव्याः त्वम् दमुद्रम् प्रथमो विशालजो देवेभ्यः स्वमवत्सरः स्वपरिपार्थिवमृतो दिव्या च सोमधर्माभिः त्वाम् विप्रा सोमतिभिर्विचक्षणशुभ्रम् हिन्वन्ति धीतिभिः अपमानादृक्षणपवित्रवधिधारय मरुत्वम् सोमत्सरा इन्द्रियाहया मेधामभिप्रजांसि च अपोदारः परिगोधमर्षतीन्दुर्गियानः सोतृभिः जनयन् ज्योतिर्मन्दनाः अवीव सद्गाः कृण्वानो न निर्निजम् मम स्वमधुमत्तमयिन्द्राय सोमकृतवित्तमोमदाः महिद्युक्षतमोमदाः यस्य देवीत्वा वेषभोरेषायस्य पीता स्वर्विदाः सुप्रकेतो अभ्यक्रमीदिषोच्चावाजन्नैतसः सङ्ख्याहङ्गदेव्यापवमानजनीमालिद्युमत्तमः अमृतत्वाय घोषजाः येनानवग्भोषद्यङ्गोन्मृते येन विप्रासः पिले देवानाम् सुम्ने अमृतस्य चारुणोजेरस्रवांशानसुः एषस्य धाराया सुतोम् यो वारेभिः पपते मदिन्तमः क्लीरन्नोर्विहपामीव यपुश्रियाप्या अन्तरस्मानो निर्गाहृन्दोजसा अभिव्रजम् तत्निषेगव्यमश्यम् वर्मीव धृष्णवारूज आसोतापरीषम् च स्वन्नस्तोमभक्तुरम् रजस्तुरम् महाक्रक्षबोधप्रुतम् सहस्रधारम् वृषभम् पाजोवृधम् प्रियम् देवाय जन्माने ऋतेन ऋतजातो विपावृधे राजा देवहृतम् बृहत् अभिद्युम्नम् बृहज्जसयिषस्पते दिधीः देवदेवयोः विकोशम् मध्यमम् युङ्ग आवच्छस्व सुचक्षसम्भोस्तुतो विशाम्बन्धिर्न विस्मतिः वृष्टिम् दिवः पावस्वरीतिमपाञ्जिन्वागविष्टये धियाः एतमुच्यम् मा दच्युतम् सहस्रधारम् वृषभम् दिवोरुः
यस्य नयेन्द्र पिबाद्यस्य मरुतो यस्य वाद्यमनाभगः आयेन मित्रावरुणाकरा महजेन्द्रमवसे महे इन्द्राय सोमपात वेन्द्रभिर्यतस्वायुधो मचिन्तमः पवस्वमधुमत्तमः इन्द्रस्य हार्दी सोमधारमाभि समुद्रमिव सिन्धवः दुष्टो मित्राय वरुणाय वाजवे जीवो विष्टम्भवुत्तमः परिप्रधन्वेन्द्राय सोमस्वादुर्मित्राय भूष्णे भगाय इन्द्रस्ते सोमसुतस्य बेजाः क्रत्वे दक्षाय विश्वे च देवाः देवामृताय महेक्षयाय स शुक्रो अर्षदिव्यः पीयूषाः अवस्व सोम महान् समुद्र पिता देवानाम् विश्वाभिधाम शुक्रपवस्व देवेभ्य सोम दिवे पृथिव्यै सञ्च प्रजालैः दिवो धत्तासि शुक्रपीयूषः सत्ये विधर्मन्वाजीपवस्व अवस्वमद्युम्ने सुधारो महाबवीनामनो भूर्यः नृभिर्ये मानो जज्ञानभूताक्षरद्विश्वानि मन्त्रस्वर्विद् इन्दः पुनानः प्रजामूरानः करद्विश्वानि द्रवीणानि नः अवस्वतो भक्रद्वेदक्षाया शोरनिक्तो वाजीधराय सन्ते सोता रोगसम्मदाय पुनन्ति सोमम् महे जुम्नाय सुसंज्ञानम् गणिम् गृजन्ति पवित्रे सोमम् देवेभ्य इन्दुम् इन्दः पवित्रचारुर्मदायापामुपस्थे कविर्भगाय विभर्ति चार्विन्द्रस्य रामयेन विश्वानि वृत्रा जघान विभञ्जस्य विश्वे देवासो गोभिः श्रीतस्य नृभिः सुतस्य नसो बालो अक्षासहस्रधारस्थिरः पवित्रमदिवानभव्यम् सभाज्यक्षासहस्रारेता अद्भिर्मृजानो गोभिः श्रीणानः प्रसोमयाहीन्दस्य कुक्षाटभिर्जयमानो अद्रिभिः सुतः असर्जिभाजीरः पवित्रमिन्द्राय सोमः सहस्रधारः अञ्जन्तेनम् मध्वोदसेनेन्द्राय वृष्णयिन्दुम् मदाय देवेभ्यः स्वावृथापाजसेपोवसानम् हरिम् वृजन्ति इन्द्रिन्द्राय दोसते निदोसते श्रीरन्नुग्रो ऋणन्नपः पर्योषः प्रथम् भवाजसातये परिवृत्राणि सक्षणीः ऋणस्तरध्यारिणयानयीयसे अनहित्वा सुतम् सोममदामसि महेशमर्यराज्ये वाजाङ्गभिपवमानप्रगाहसे अजीजनो हि पवमानसूर्यम् विधारे सक्मनापजाः योजीरजारम्भमानः पुरम् ध्या अभीजनो अमृतमध्येष्वामृतस्य धर्मन्नमृतस्य दारुणः सदा धरो वाजमच्छासनिष्यदत् अभ्यभिस्रवसा तदर्जिरोत्सन्नकञ्चिज्जनपानमक्षीतम् सर्याभिर्नभरमानो गमस्योः आदीम् केचित्पश्च माना स आप्यम् वसृतो दिव्या अभ्यानूषत वारम् न देवस्य विताव्योन्मुदे ये सोमप्रथमावृक्तपरिगणो मये वाजाय श्रवासे धियम् ददुः सत्त्वन्ना वीरवीर्याय चोदय
जीवप्येजोरम् पूर्णम् यदुक्षम् महोगाः जीवानिरधुक्षत इन्द्रामभिजायमानम् सरस्वरन् अजय जिमे पापमानरोदसी इमा च विश्वा भुवनाभिमद्मनाः यूथेन निष्ठा वेढवो वितिष्ठसे सोम पुराणो अव्ययेवादेशु सुर्णक्रीलन्पपमानो अक्षाः सहस्रधारशतवादहिन्दुः येन पुनानो धूमान्द्रायेन्द्रायेन्दुः पवते स्वादुरूर्मिः राजसनिर्वरिवो विद्वयोधाः सपवस्वतः मानप्रधन्योऽंसेधम् रक्षाम् सपदुर्गहाणि स्वायुधस्सा सह्वान् सोमशत्रून् अजारुचा हरिण्यापुनानो विश्वाद्वेषाम् जनति स्वयुग्मभिः सूरो न स्वयुग्मभिः धारा सुतस्य रोचते पुनानो हरिषो हरिः विश्वाय ध्रुपरियात्रिग्मभिः सप्तास्येभिरृग्मभिः त्वम् यत्पणीनाम् विदो वसुधम् मातृभिर्मर्जयसि स्व आदमारुदस्य धीतिभिर्दमे रावतो न समसद्यत्रारणन्ति धीतयः त्रिधातो विररुढे गर्वयोदधे रोच मानोपयोदधे पूर्वावलो प्रदिशम् जाति चेति तत्सम् रश्मिभिर्यतते दर्शतो रसो दैव्यो दर्शतो रसाः अग्मन्नुत्थानि पुंसेन्द्रम् चैत्राय हर्षयन् वज्रस्तयद्भवथो अनाभच्युता समस्वनाभच्युता वावूनो धियो विव्रता निजनानाम् रक्षारिष्टम् हृतम् विलग्ब्रह्मा सुन्दन्दमिच्छतीन्द्रायेन्दोपरिश्रम जनादिभिरोषधीभिः पर्णेभिः सगुणानाम् आद्वारो अस्मभिर्जुभिर्हिरण्यवन्दमिच्छतीन्द्रायेन्दोपरिश्रम सारुरहन्ततो विषगो बलप्रक्षिणी नना नानाधियो वसूयवो नुगाजीवतस्थिमेन्द्रायेन्दोपरिश्रम अश्वो बोला सुखम् रथम् हसरामोपमन्त्रिणाः शेभो रोमन्वन्तौ भेदौ वारिन्मण्डूकयिच्छतीन्द्रायेन्दोपरिश्रम शर्यनावरिदोपमिन्द्रः पिबदुरत्रः बलम् दधान आत्मनीकरिष्यन् वीर्यम् महदिन्द्रायेन्दोपरिश्रव आपरस्वदिगाम् वदार्जीगात् सोममेद्वः सुतरागेन सत्येन श्रद्धया तपसा सुत इन्द्रायेन्दोपरिश्रव अर्जन्यावृद्धम् महिलम् तम् सूर्यस्य दुहिता भारत अङ्गलम् धर्वा प्रत्यग्रभ्रन्तम् सोमेन समादुरिन्द्रायेन्दोपरिश्रमदम् मृतद्यम् न सत्यम् वदन् सत्यकर्मन् श्रद्धाम् वदन् सोमराजन् धात्रा सोमपरिष्कृत इन्द्रायेन्दोपरिश्रम सत्यमुग्रस्य बृहतः संश्रवन्दितम् श्रवाः संयन्ति रसिनो रसाः पुनानो ब्रह्मणाभरिन्द्रायेन्दोपरिश्रव यत्र ब्रह्मापवमानसन्दस्याम्बाचम् वदन् ग्राम्नासो मे महीयते सोमेनानन्दम् जनयन्निन्द्रायेन्दोपरिश्रव यत्र ज्योतिरजस्रम् यस्मिन् लोके स्वर्हितम् तस्मिन् माम् देहि पवमानामृते लोके अक्षीत इन्द्रायेन्दोपरिश्रव यत्र राजा वैवस्वतो यत्रावरोधनम् दिवः यत्रामोर्यह्वधीरापस्तक्रमामृतम् कृधीन्द्रायेन्दोपरिश्रव
यत्रानुकामञ्चरणङ्गनायेर्हिरिवेदिवः लोकायत्र ज्योतिष्मन्दस्तत्र मामृतम् कृधीन्द्रायेन्दोपरिश्रव यत्र माय कामाश्च यत्र भ्रद्रश्च विष्टवम् स्वधाजयत्र नृत्यश्च तत्र मामृतम् कृधीन्द्रायेन्दोपरिश्रव यत्रानन्दाश्च मुदाश्च मुदः प्रमुदासते कामस्य यत्राप्ताः कामास्तत्र मामृतम् कृधीन्द्रायेन्दोपरिश्रव यजेन्दो प्रवमानस्यानुदामान्यक्रमीत् समागस्व प्रजायस्ते सोमापि धन्मन इन्द्रायेन्दोपरिश्रव मन्त्रकृताम् सोमैः कस्य भोद्वध्वजम् गिराः सोमम् नमस्य राजानम् यो यज्ञे वीरुधाम् परिरिन्द्रायेन्दोपरिश्रव सप्तदिशो नारूजा सप्तहोतार ऋत्विजाः देवादित्याये सप्तदेभिः सोमाभिरक्षण इन्द्रायेन्दोपरिश्रव ते राजन् श्रितम् हविस्तेन सोमाभिरक्षणः अदादीमानस्तादीम् मोच न किञ्च नाम मदिन्द्रायेन्दोपरिश्रव यत्र तत्परमम् पदम् विष्णोल्लोके महीयते देवैः सुकृतकर्मभिस्तत्र मामृतम् कृतीन्द्रायेन्दोपरिश्रव यत्र तत्परमाय्यम् भूतानामधिपतिम् भावभावी च योगीश्च तत्र मामृतम् कृतीन्द्रायेन्दोपरिश्रव यत्र लोकास्तलोचय श्रद्धया तपसाधिताः तेजश्च यत्र ब्रह्म च तत्र मामृतम् कृतीन्द्रायेन्दोपरिश्रव यत्र देवा महात्मानस्येन्द्राश्च मरुद्गणाः ब्रह्मा जयत्रविष्टश्च तत्र मामृतम् कृतीन्द्रायेन्दोपरिश्रव यत्र गङ्गा च यमुना च यत्र प्राची सरस्वती यत्र सोमेश्वरो देवस्तत्र मामृतम् कृतीन्द्रायेन्दोपरिश्रव विश्वेश्वराय नमः अग्रे बृहन्नृषदामूर्धो अस्ताम् यज्जगन्वान्तमसो ज्योतिषाघात् अग्निर्भालुनारुषदास्वङ्गाजातो विश्वासत्मानप्राः स जातो गर्भो अधिरोदस्योरग्नेतारुर्विभृतवोषधीषु चिक्रशिशु परितमान् शक्तोन्नमारभ्यो अधिकनिकृतद्गाः विष्णोरिच्छापरममस्य विद्वान् जातो बृहन्नभिवादि तृतीयम् आचार्यस्य भजो अत्र दस्वंसो अभ्यर्थ्यन्त्यत्र अतभूत्वापि दुर्वृतो जनित्रीरन्नावृतम् प्रतिचरन्त्यन्नैः कायीम् प्रत्येषु पुनरन्यरूपासि त्वम् भिक्षुमानुषेषु होता होतारम् चित्ररसमध्वरस्य यज्ञस्य केतुम् नृसन्तम् प्रत्यर्थ्यम् देवस्य मह्नाश्रियात्वा अग्निमतीचिम् जनानाम् सदुवस्त्राण्यधपेशनानिवसानो अग्निर्नाभा पृथिव्याः अरुषो जातः पतैलाया पुरोहितो राजन्यक्षीरदेवान् आयुद्या वा पृथिवी अग्नौभेदा पुत्रो न मातरातन्त प्रजाह्यच्चो सतोजविष्टाधावगतरस्येण देवान् विप्रेः देवान् सतोजविष्टविद्वान् मृतोम् वेदुपदेह ये ऋतुरस्तेभिरग्ने त्वम् भोद्रे रामस्याजिष्टः
ोत्रमुतपोत्रम् जनानाम् धाता सिद्रविनोदारुतावा स्वाहा वयम् कृणवामाहवींसि देवो देवान्यजत्वग्निरर्हन् आदेवा नाम विबन्धामगन्मयच्छक्रवामदप्रबोधम् अग्निर्विद्वांसे दोधातोऽध्वरान् सर्जोन् कल्पयाति यद्वो वयम् रामिनाम प्रदाने विदुषाम् देवाभिदुष्टराः अग्निष्टद्विस्तमावृणादि विद्वान्येभिर्देवान् ऋतुभिः कल्पयाति यत्त्वा गत्रामनादानेन दक्षालयज्ञस्य मन्वते मत्याः अग्निष्टद्धोदाकृतविग्वीदानम् यजष्टो देवासो यजाति विश्वेषाम् ह्यध्वरामणीकम् चित्रम् केतुम् जनीदात्वा जगान सहायजस्व नृवतीरनुक्षा स्वार्हायुधाः श्रुमतीर्विश्वजन्याः यम् पाद्या वा पृथिवीयम् त्वा भस्त्वष्टायम् त्वा सुजनीमा जजान पन्धावनप्रविद्वान् पीदृजानम् जुमदग्ने समिधानो विभाहि जन्नरतिः समिद्धोरौ द्रोदक्षाय सुषुमादर्शि चिद्विभाति भासा बृहदासिग्ने मे तिरुसदीपायन् कृष्णाञ्जयेनोज्जनयन्योढाम् बृहदः पितुर्जाम् भारम् सोजस्तभायम् दिवो वसोभिररतिर्विभाति भद्रो भद्रयास च मानागात्सुधारम् जालो अभ्येति वस्त्रात् सुप्रकेतैर्जुभिरग्निर्भितिष्ठन् रसद्भिर्वन्नैरभिराममस्तात् रसयामासो बृहतो न भग्नो विन्धानाग्ने सख्य शिवस्य ीर्जस्य विष्णा बृहदस्वासो भामासो यामन्नक्तवश्चिकित्रे स्वनानयस्य भामासः पवन्ते रोचमानस्य बृहदस्तुदिवः ज्येष्ठेभिर्यस्ते दृष्टे क्रीडुमध्यर्वर्षक्ते सर्वाजभिर्नक्षदिज्ञा अस्य दुष्पादो चतुर्धानपेर्देहमानस्य स्वरजन्नियुद्भिः रत्नेभिर्योरसद्भिर्देवतमो विरेभद्भिररतिर्भादिविद्वाः सावक्षिमणीनाचलत्सि दिवस्पृथिव्योरतिर्योपत्योः अग्निसुजगस्सुजगेभिरस्वैरवस्वद्धीरवस्वाङ्गेकगम्याः प्रदेयक्षिप्रदायन्मिमन्मभुभो यथावन्द्यो नोघवेषु धन्वन्निव प्रभासित्तमग्नये यक्षवे पूरवे प्रत्रराजन् यम् वाजनासो अभिसञ्चरम् जिगावभूषणमेव व्रजम् च विष्ट दूतो देवानामसिमत्या नामन्धर्महांसरसिरोचनेन श्रीरङ्गद्वारेण्यम् वर्धयन्ति मालाभिभक्तिसजनस्य माना धनोरधिप्रपदायासि हर्यम् जिगीषते वसुरिवावसृष्टः मूरामूरकमयम् जीयित्वो महित्वमग्ने त्वमङ्गवित्से वृश्चरति जिह्वजासम् रे लिख्यते युवतिम् विश्वतिस्सन् कोचिज्जायते सनयासुलम् जोपने तस्थौ पलितो धूमकेतुः अस्रातापो वृषभो न प्रवेदि सचेतसोऽयम् प्रणयम् समर्थाः लोक्यते रतस्कारामनग्गूरसनाभिर्दसवीरभ्याधीराम् इयम् ते अग्नेरव्यसीमनीषा युक्त्वा रथम् न सुजयद्भिरङ्गैः ब्रह्मचले जातमे दो नमश्चेयम् जगी सदमि बद्धानीभूत्
रक्षाणो अद्यतनयानि दोका रक्षोतनस्तन्वो अप्रयुच्छन् एकः समुद्रो धर्मो रजीरामस्मद्धृतो भूरि जन्मापि चष्टे सिधत्योधम् न्यञ्जारुपस्तवुत्सस्य मध्ये निहितम् पदम् वेः समानम् नीलम् वृषणोपसानाः सञ्जग्निरेव हिता अर्वाचीभिः ऋतस्य पदम् कवयो निपान्ति गुहानामानि दधिरे पराणि ृदारिणी मालिनी सन्दधाते मित्वाशिशुम् यज्ञदुर्बद्धयन्ति विश्वस्य नाभिम् शरदो ध्रुवस्य गवे चित्सन्धम् मनसाभियन्ताः ऋतस्यैव तनयः सुजातविषो वाराय प्रतिभस्वजन्ते अधिवासम् रोदसी वावसाने घृतैरन्नैर्वा वृथा देवधूनाम् सप्तस्वश्रीरघुषीर्वावसानो विद्वान्मध्वबुज्यभारादृशेकम् अन्तर्ये मे अन्तरिक्षे पुराजा इच्छन्वव्रिमाविदत्पूषणस्य सप्तमर्यादा कवयस्तदक्षस्ता सा मे कालिदभ्यम् लोकात् आयोर्घस्कम्भभूपमस्य नीले वसाम्बि सर्गे धर्मे ऋतस्थौ असत्यदच्च परमे व्यो मन्दक्षस्य जन्मन्नदीतेरुपस्थे अग्निर्घनप्रथमजा ऋतस्य पूर्व आयुनिवृषभस्य धेनुः भद्रन्नो अभिवादयमनाः ओ